सरिष्याणां सपरिवाराणां ಶ್ರೇಯಸ್ತ್ರಿವಿಜೀವೀರಾರಾಗ್ರಸ್ತಾರ್ಥಂ ಪಾದಪೂಜಾಂ ಆಚಾರ ಮುಖೇನ ಕಾರಯಿಷ್ಯೆ. ನೀವೆಲ್ಲರೂ ಮತ್ತು ಸೇವಾಕರ್ತರು ನಿಮ್ಮ ಗೋತ್ರವನ್ನು, ನಕ್ಷತ್ರವನ್ನು, ರಾಶಿಯನ್ನು, ಹೆಸರನ್ನು ಹೇಳ್ಕೊಳ್ಳಬೇಕು ಮತ್ತು ಫ್ಯಾಮಿಲಿ ಮೆಂಬರ್ಸ್ ಎಲ್ಲರ ಹೆಸರನ್ನು ಹೇಳ್ಕೊಳ್ಬೇಕು. మీరందరూ గోత్రం చెప్పాలి, నక్షత్రం చెప్పాలి, రాశి చెప్పాలి, ఫ్యామిలీ మెంబర్స్ పేరు చెప్పాలి. நீங்க எல்லாம் முன்னே கோத்திரத்தை சொல்லிக்கணும், நட்சத்திரம் சொல்லிக்கணும், ராசி சொல்லிக்கணும், பேர் சொல்லிக்கணும். குடும்பத்தில் இருக்கிற எல்லாரும் பேரு சொல்லிட்டு பிரார்த்தனை பண்ணிக்கலாம். एतेषां सेवाकर्तॄणां सकुटुम्बानां कनक पादपूजा, कनक महापूजा, रथोत्सव, रथरथोत्सव, स्वर्णरत्नोत्सव, नवरत्नरथोत्सव, गजोत्सव, सेवाकर्तॄणां दिनैक संपूर्ण सेवाकर्तॄणां वत्ससमर्पण सेवाकर्तॄणां सकुटुम्बानां सपरिवाराणां क्षेमस्थैर्यविजयवीर्यारोग्यैश्वर्याभिवृद्ध्यर्थं यजमानस्य सर्वार्थ सर्वापच्छान्ति दीर्घायुषाभिवृद्ध्यर्थं श्रीमद् राघवेन्द्र सन्निधौ पादपूजाख्यं कर्म करिष्ये. कन्याराजजातानां श्रीमत्सुरेन्द्र श्रीपादानां सरिष्याणां सपरिवाराणां श्रेयस्त्रिविजयवीर्यारोग्यैश्वर्यार्थं आदौ श्रीमदानन्दैर्सुमा प्रक्षालनं च करिष्ये. आदौ श्रीमदानन्दैर्सुमा प्रक्षालनं च करिष्ये. श्रीमदानन्दे सुगुरुवन्दगीता श्रीमन्मूरामनाय नमः. इदं ते पाद्यं सुपाद्यमस्मिन् राष्ट्रे क्षेमावे सुतो देवी पश्याम्यापहम्. दक्षिणं पादोने राष्ट्रन्यं मध्यामि पूर्वमन्यो परमन्नं देवाराष्ट्रस्य गुप्ता अवश्यापरुद्धयापपादावने जने विषन्तन्निर्दहन्तु मे. श्रीमद् राघवेन्द्रे तूरन्तर्गत भारती मुख्य प्राणान्तर्गत सीतापति श्रीमन्मूलरामचन्द्राय नमः. इदं ते पाद्यं सुपाद्यम् अस्मिन् राष्ट्रे क्षेमावे शतो देवी प्रतिपश्याम्यापः. शम्पादुने राष्ट्रन्यं मध्यामि पूर्वमन्य परमन्यं देवाराष्ट्रस्य गुप्ता अवश्यापरुद्धे अपपादावने जने द्विषन्तन्निर्दहन्तु मे. పాదపూజ ఆಗುತ್ತೆ ಎಲ್ಲರೂ ప్రార్థన ಮಾಡ್ಕೊಳ್ಬೇಕು. పాదపూజ జరుగుతుంది, ప్రార్థన చేసుకోవాలి. పాదపూజ നടക്കും, తిరువడి పూజ നടക്കും, എല്ലാവരും പ്രാർത്ഥിക്കും. Now starting ಪಾದಪೂಜಾ pray to ಪ್ರಹ್ಲಾದರಾಜರು. ಪಾದಪೂಜಾ ಪ್ರಚಲಿಷ್ಯತೆ, ಸರ್ವೇ ಪ್ರಾರ್ಥನಾ ಕರಣೀಯ. ಓಂ ಶ್ರೀ ರಾಘವೇಂದ್ರಾಯ ನಮಃ. ಓಂ ಸಕಲ ಪ್ರದಾತ್ರೇ ನಮಃ. ಓಂ ಕ್ಷಮಾ ಸುರೇಂದ್ರಾಯ ನಮಃ. ಓಂ ಸವಾದ ಭಕ್ತ ಪಾಪಾದ್ರಿಭೇದನ ದಿಷ್ಟಿವಜ್ರಾಯ ನಮಃ. ಓಂ ಹರಿಪಾದ ಪದ್ಮಶ್ರೀ ಮಣಾಲಬ್ಧ ಸರ್ವ ಸಂಪದೇ ನಮಃ. ಓಂ ದೇವಸ್ವಭಾವಾಯ ನಮಃ. ಓಂ ಇಷ್ಟಪ್ರದಾಯ ನಮಃ. ಓಂ ಭವ್ಯಸ್ವರೂಪಾಯ ನಮಃ. ಓಂ ಸುಖಧೈರ್ಯಾಲೇ ನಮಃ. ಓಂ ದುಷ್ಟಗ್ರಹ ನಿಗ್ರಹಕರ್ತ್ರೇ ನಮಃ. ಓಂ ದುಸ್ತೀರ್ಣೋಪಪ್ರಸುಂದರೇತವೇ ನಮಃ. ಓಂ विद्वत्परिघ्ने महाविजयदाय नमः. सन्तानप्रदाय नमः. तापत्रय विनाशकाय नमः. ओं चक्षुप्रदायकाय नमः. ओं हरिचरणसरोजो भूषिताय नमः. दुर्दकाण्डदा भूषिताय नमः. ओं सर्वतन्त्रस्वतन्त्राय नमः. श्रीमध्ववर्धनाय नमः. ओं सतत सन्निहिता शेषदेवता समुदायाय नमः. श्रीसुविन्दवरपुत्रकाय नमः. ओं वैष्णव सिद्धान्त प्रतिष्ठापकाय नमः. ओं मिथुकुलतिलकाय नमः. ओं ज्ञानभक्तायुरारोग्याय सुपुत्रादिवर्धनाय नमः. प्रतिवादमातङ्गकण्ठैरवाय नमः. ओं सर्वविद्याप्रवीणाय नमः. दयादाक्षिण्णवैराग्याय शालिने नमः. ओं रामपादाम्बुजासक्ताय नमः. ओं रामदासपदासक्ताय नमः. ओं रामकथासक्ताय नमः. ध्रुवाय नमः. वैष्णवैन्देवरिन्दवे नमः. ओं शापानुग्रहशक्ताय नमः. मगम्ये नमः. ओं महास्ते नमः. ओं श्रीमध्वदुद्धाभ्यन्द्रमदे नमः. ओं पदवाक्यप्रमाणपारावारभारङ्गताय नमः. ओं। योगीन्द्रगुरवे नमः। मन्त्रालयाय नमः। परमहंसगुरुराजकाचार्याय नमः। समग्रटीकाव्याख्याकर्त्रे नमः। चन्द्रिकाप्रकाशकारणे नमः। ओं सत्याधिराजगुरवे नमः। ओं भक्तवत्सलाय नमः। प्रत्यक्षफलदाय नमः। ओं ज्ञानप्रदायकाय नमः। सर्वपूज्याय नमः। तर्कदाण्डव्याख्याकर्त्रे नमः। ओं कृष्णद्वैपायनसुहृदे नमः। ओं आर्यानुवर्तने नमः। निरस्तोराय नमः। निरुद्धवेदाय नमः। ओं प्रत्यत्मुखत्वानुभाषाय नमः। यमनियमासनप्राणायाम प्रत्याहारध्यानदानसमाध्यष्टाङ्गयोगानुष्ठानिष्ठाय नमः। ओं साङ्गाम्नाय कुशलाय नमः। ध्यानमूर्तये नमः। तपमूर्तये नमः। ओं जपप्रख्याताय नमः। दुष्टदीक्षकाय नमः। शिष्टरक्षकाय नमः। ओं टीकाप्रत्यक्षार्थप्रकाशकाय नमः। सयोपाषण्डध्वान्तभास्कराय नमः। ओं रामानुजमवर्तकाय नमः। विष्णुभक्ताग्रेसराय नमः। सदोपास्थानुमते नमः। ओं पञ्चवेदप्रत्यक्षस्थापकाय नमः। अद्वैतमूलनिर्ग्रन्थनाय नमः। कुष्ठारोगनाशकाय नमः। ओं अग्रसम्पत्प्रात्रे नमः। ब्राह्मणप्रियाय नमः। वासुदेवप्रतिमाय नमः। ओं कोविदेशाय नमः। वृन्दावनरूपिणे नमः। वृन्दावनान्तर्गताय नमः। ओं चतुरूपाश्रयाय नमः। निरीश्वरवर्तकाय नमः। सम्प्रदाय प्रवर्तकाय नमः। ओं जयराजमुख्याय प्रावेत्रे नमः। भाष्यटीकाद्यवृद्ध ग्रन्थकर्त्रे नमः। सदा स्वस्थानक्षेम चिन्तकाय नमः। ओं काषाय जयलभूषिताय नमः। दण्डकमण्डलमण्डिताय नमः। चक्ररूपहरिनिवासाय नमः। ओं लसतूर्ध्वपुण्ड्राय नमः। ओं गात्रदुष्टधराय नमः। ओं सर्वसज्जनवन्दिताय नमः। मायैकर्मन्दिमतमृतकाय नमः। वादामल्यर्थवादिने नमः। ओं स्वां सजीवाय नमः। माध्यमिकनूरकुठाराय नमः। ओं प्रतिपदं प्रत्यक्षं भाष्यटीकार्थस्वारस्यग्राहिणे नमः। वामशिग्राय नमः। ओं गन्धर्वैणे नमः। वैराग्रहे नमः। भाट्टसङ्ग्रहकर्त्रे नमः। ओं दूरीकृताय षड्वर्गाय नमः। भ्रान्तिनैशविदुराय नमः। ओं सर्वपण्डितसम्मताय नमः। अनन्तवृन्दावन निलयाय नमः। सुप्रभाव्यर्थोक्त्वे नमः। यथार्थवचनाय नमः। ओं सर्वगुणसमृद्धाय नमः। अनादिविच्छिन्नगुरुपरम्परोपदेशलब्धमन्त्र जप्त्रे नमः। सुसरूताय नमः। राजाय राजाय नमः। ओं गुरुसार्वभौमाय नमः। श्रीमूलरामार्चक श्रीमद्राघवेन्द्रतीर्थ यतीन्द्राय नमः। ओं नमः इति। श्रिये जातस्यार्याशम्मयोरिभ्यो दाति श्रीमदानामृतत्वान् भवन्त्यत्तादिमदामितद्रों श्रेयेवैनं तत्सेमा दाति सन्तमुषां षट्कृतं सन्तत्सै सन्धीते प्रजया पशुभिर्ये एवं वेद। अद्य पूर्वोच्चरिते गुणसे संनिष्ठां ततो श्री श्रीमद्राघवेन्द्रतीर्थगुरुन्द्रकृत भारतीय मुख्य प्राणान्तगीतां श्रीमन्मूरां प्रणयासीतां श्रीमन्मूरां प्रीत्यर्थम् उत्तरकुलनक्षत्रकन्याराजजातानां श्रीमत्सुरेन्द्रश्रीपादानां सहिष्याणां सुपरिवाराणां श्रीमत्सर्वजीवीराराग्यस्वार्थं कनकाभिषेकम् आचारमुखेन कारिष्ये। एतेषां सेवाकर्तॄणां सकुटुम्बानां सुपरिवाराणां श्रीमत्सर्वजीवीराराग्यस्वार्थं ಕನಕಾಭಿಷೇಕಂ ಆಚಾರಮುಖೇನ ಕಾರಿಷ್ಯೆ. ಕನಕಾಭಿಷೇಕ ಆಗುತ್ತೆ, ಎಲ್ಲರೂ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡ್ಕೊಳ್ಬೇಕು. ಪ್ರಾರ್ಥನೆ పండికరం కనకాభిషేకం కనకాభిషేకం ప్రార్థన చేసుకోవాలి. గంధద్వారాంధ్రాదృఢా నిత్యపుష్టాంకరేణి ఈశ్వరీం సర్వభూతానాం తామోపక్వయే శ్రీం. దేవ సోమా ओम देवस्तत्त्वादविदप्रथमे अस्मिनोर्बाहुभ्याम् ऊष्णोऽस्ताभ्याम् अस्मिनोर्भेदज्ञेन तेजसे ब्रह्मवद्ददायाभिषिञ्चामि। देवस्तत्त्वादविदप्रथमे अस्मिनोर्बाहुभ्याम् ऊष्णोऽस्ताभ्याम् सरस्वत्येवासं यङ्करुयन्ते नाद्ये साम्राज्येन अभिषिञ्चामि इन्द्रस्य त्वा साम्राज्येन अभिषिञ्चामि बृहस्पते त्वा साम्राज्येन अभिषिञ्चामि। भूर्भुवस्सु भूर्भुवस्सु भूर्भुवस्व कनकाभिषेकोऽस्तु। भूर्भुवस्सु भूर्भुवस्सु भूर्भुवस्व पुष्पाभिषेकोऽस्तु। निखिलगुणनिकायं नित्यनिर्धूतहेयं शुभतममतिमेयं शुद्धसौख्याप्तिपायं सकलनिगमगेयं सर्वशक्ताभिधेयं नवजनकायं मौमिलक्ष्मीदायं कुसुमयजोरं मारिकागन्धसागारं गजगन्धदासं सर्वलोकैकदीपं सुखविनचरित्रं बुद्धविद्याज्ञमित्रं नवनवगुणसान्दं नवविमद्वाक्यगन्धं श्रीराघवेन्द्रस्तोत्रवर्धनानन्दरक्षस्वयम्भो योषादम्बिल्लभारस्तुकुसमुदितेस्तज्जिरसङ्गिरामः याभिस्सन्निश्रुताभिर्निरवधिवसुधा विस्तृता सा स्वापि क्षोणीगीर्वाणगम्यं परिमलमुतलं साम्प्रतं सम्प्रपेदे श्रीमतो राघवेन्द्रस्य नमापदपङ्कजे कामिदाशेषकल्याणकल्याणकल्पवादपो गुरुश्रीराघवेन्द्राय त्वामहं शरणं गतः। ज्ञानं भक्तिं च वैराग्यं दत्त्वा त्वं रक्षाम्। ओम राजाजराजाय प्रज्ञदायिने नमो इं वै स्मरणाय कुर्महे समे कामान् काम कामाय मुख्यं कामेश्वरो वै स्मरणो दातुं कुबेराय वै स्मरणाय महाराजाय नमः। यो वैतां ब्रह्मणो वेदामृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्मा चाष्कीर्तिं प्रयान्तु। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेवे च विद्महे विष्णुमते धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीमद्राघवेन्द्र भारती मुख्य प्राणान्तकन सीतापति श्रीमन्मूरामराय नमः। विविधोक्तमन्त्रपुष्पं समर्पयामि। श्रीमद्वैष्णवलोकजाल गुरु श्रीमत्परिविराट् शास्त्रे देवगुरुसदामृतप्रत्योगोत्रस्वरो चेतोधीरुत्ताजरोसौख्यं पद्गुरो ಶ್ರೀಮತ್ಸದ್ಗುರು ರಾಘವೇಂದ್ರ ಕುರ್ಯಾತ್ ಧ್ರುವಂ ಮಂಗಳಂ. ಎಲ್ಲರೂ ಈ ಮಂತ್ರವನ್ನು ಹೇಳಬೇಕು. ಶ್ರೀಮತೋ ರಾಘವೇಂದ್ರಸ್ಯ ನಮಾಮಿ ಪದಪಂಕಜೆ ಕಾಮಿತಾ ಅಶೇಷ ಕಲ್ಯಾಣ ಕಲನ ಕಲ್ಪಪಾದಪೌ ಪೂಜ್ಯಾಯ ರಾಘವೇಂದ್ರಾಯ ಸತ್ಯಧರ್ಮ ರತಾಯ ಚ ಭಜತಾಂ ಕಲ್ಪವೃಕ್ಷಾಯ ನಮತಾಂ ಕಾಮಧೇನವೇ. ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಅನೇನ ಪಾದಪೂಜಿತ ಕನಕಾಭಿಷೇಕೇನ ಭಗವಾನ್ ಶ್ರೀಮದ್ ರಾಘವೇಂದ್ರ ತುರಂದ್ರಿತ ಭಾರತಿ ಮುಖ್ಯ ಪ್ರಾಣಾಂತಕದ ಸೀತಾಪತಿ ಶ್ರೀಮನ್ಮೂರಾಮಚಂದ್ರ ಪ್ರೀತಾಂ ಸುಪ್ರೀತೋರ್ಧೋತು ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು. ಯತ್ಸರ್ವಣ ಸಂಪೂರ್ಣ ಸರ್ವದೋಷವಿರ್ಜಿತ ಪ್ರೀತಾಂ ಪ್ರೀತೇವಾಲಂ ವಿಷ್ಣುರ್ಮೇ ಪರಮಸ್ಫೂರ್ತೆ. ರಾಜಾಜರಾಜ ಗುರು ಸಾರ್ವಭೌಮ ಗೋವಿಂದ ಗೋ ಪ್ರಹ್ಲಾದ ವರದ ಗೋವಿಂದ ಗೋ.